देवाऊचु। जय दुर्गे महेशानी जयात्मीय जनप्रिये त्रैलोक्यत्राणकारिणे शिवाय ते नमो नमः। नमोक्तिप्रदायिने पराम्बायै नमो नमः। नमः समस्त संसारोत्पत्तिस्थित्यन्तकारिके कालिकारूपसम्पन्ने नमस्ताराकृते नमः। छिन्नमस्तास्वरूपायै श्रीविद्यायै नमोऽस्तु ते। भुवनेशी नमस्तुभ्यं नमस्ते भैरवाकृते नमस्तु बगलामुखे धूमावत्यै नमो नमः। नमस्त्रिपुरसुन्दर्यै माताङ्गे ते नमो नमः। अजितायै नमस्तुभ्यं विजयायै नमो नमः। जयायै मङ्गलायै ते विलासिन्यै नमो नमः। दोक्तृरूपे नमस्तुभ्यं नमो घोराकृते स्तुते। नमो अपराजिताकारे नित्याकारे नमो नमः। शरणागतपालिन्यै रुद्राण्यै ते नमो नमः। नमो वेदान्तवेद्यायै नमस्ते परमात्मने अनन्तकोटिब्रह्माण्ड नायिकायै नमो नमः।